नमः। हरि ओम। श्रीमहागणाधिपते नमः। गणानां त्वा गणपतिं हवामहे कविं हवेनामुपस्रवस्तहं ज्येष्ठराजं ब्रह्मणाः ब्रह्मणस्पतानः शृण्वन्नो दिवि स्वेदसाधनं। श्रीमहागणाधिपते नमः। ॐ तच्छंह्योरावृणेवने घातं यज्ञाय घातं यज्ञपतिः दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगागुभेषजं षण्णोऽस्तु दिवदे षिञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादो स भूमिं विश्वतो भूत्वा अच्छतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं उधामृततत्त्वशेषानना यधन्येनादिरोहिति। एतावानस्य महिमा अतोऽध्याय गुच्छ पुरुषः पादोऽस्य विश्वभूतानि दिपादस्यामुदं दिवि दिवादोद्भवुधे पुरुषः वादोः देहविवातु नः ततो विश्वं व्यक्रामतो सासरासने अभि तस्मान्निराजायतः विराज अति पुरुषः स जातो अच्छरिच्छत पच्छा भूमिमधो पुरः यत्पुरुषसेना हविषः देवा यज्ञवदन्वत वसन्तस्य श्रीराज्यं ग्रीष्म यद्वस्य रध्वति सप्तासा सम्परिधया ते सप्तसविभूतः देवायज्ञज्ञं तन्वाना अवद्धरपुरुषं पशुं तयज्ञपरिशिपोक्षन्नो पुरुषजातमघ्रतः तेन देवा अयजन्त साध्यारुषयच्छदे अस्माः यज्ञः सर्वतः संवृतं वृषदाज्यं वसुगुस्थागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्यध्याये तस्मायज्ञः सर्वतः रुजसामानि जज्ञरे चन्दागुंसं जज्ञरे तस्मा यदु तस्मा अजायतः तस्मा अजायन्त एके चो भयादतः ग्रावोह जग्धरे तस्मा तस्मजातयायतः यत्पुरुषं व्यदधु हरिदा व्याकल्पयन् मुखं किमस्य कौ भावो कावूरोपादावुच्छेदे ब्राह्मणस्य मुखमासीदु भावो राजन्न कृतः ऊरु तदस्यद्भैष्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायतः मुखातिन्नुजागृष्यः प्राणाद्वायुरजायतः नाभ्यासीदं तरिष्यं शीर्षोधो सुभवच्छत पद्याः भूमिश्लोकल्पयन् वेदाहं पुरुषमहान्तम् आदिच्छवरं प्रमदस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृद्भाव्यं यदा ते दाता पुरस्था जमुदा जहार शक्रप्रविद्धामृतस्थः तमेवं विद्म अमुतमिहं भवति। नान्यः पन्द अयनाय युद्वते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासं तेह नागं विना नश्यदन्ते यत्प्रभूर्विसाधन्ति देवा अभ्यसम्भूतः पृथिवीरसाय विश्वकरणां समवच्छदादि अस्य तस्य विदधं धूपमेधि तत्पुरुषं विश्वमाजानमघ्नेः वेदाहमेदं पुरुषमहान्तम् आदिच्छवनतमतस्तवर तमेवं विद्म अमृतं ह्यं भवति। नान्यपं नायनायनाय प्रजापतिशशि गर्भे अन्तः अजायमतस्य धीरः हर्यानन्ति योनिं मरजवरमिच्छन्ति वेदसः यो देवोभ्यो आदपतिः यो देवो न पुरोहितः पूर्वो देवोभ्यो जातः नमो ब्राह्मणे ऋषब्राह्मं जनदेवस्ते यद्वैश्वतस्सन्वसे वीष्यते लक्ष्मीत्यपत्यौ अहोरात्रपार्श्वे नक्षत्रारूपस्विनो व्यात्तम् इष्टं मनीषाना अवं मनीषाना सर्वं मनीषाना तच्छंयोरावृणे वने घातं यज्ञाय घातं यज्ञपतिः दैवेः स्वस्तिरस्तुना स्वस्तिर्मानुजेन्ध्वय ऊर्ध्वं जिगागवेशजं चन्नास्तु दिवदेः चन्द्रतुष्वते। ॐ शां दिश्यां दिश्यान्तिः।